ॐ श्रीमात्रे नमः अष्टादशशक्तिपीठस्तोत्रम् ॐ लङ्कायां शाङ्करे देवी कामाक्षी काञ्चिकापुरी प्रद्युम्ने देवी चामुण्डा क्रौञ्चपट्टने अलम्पुरी जोगुलाम्बा श्रीशैले भ्रमराम्बिका कोल्हापुरी महालक्ष्मी माहुर्ये एकवीरिका उज्जयिन्यां पीटिकायां पुरहोतिका ओढ्याणे गिरिजा देवी माणिक्या दक्षवाटिका कामरूपी हरिक्षेत्रे प्रयागे माधवेश्वरी ज्वालायां वैष्णवी देवी गया माङ्गल्यगौरिका वाराणाश्यां विशालाक्षी काश्मीरे तु सरस्वती अष्टादशशक्तिपीठानि योगिनामतिदुर्लभं सायंकालं पटे नित्यं सर्वशत्रुविनाशनं सर्वादीन्हरं रोगं सर्वसम्पत्करं शुभम्